ॐ श्री गणेशाय नमः। श्री कामाख्यास्तोत्रम्। जय कामेश चामुण्डे, जय भूतापहारिणी, जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जय जय जम्भे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी हरिप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूपप्रदीपे च नीलकूटनिवासिनी निशुम्भशुम्भमथनी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। वपानाढ्यवक्त्रे त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। छागतुष्टे महाभीमे कामाख्ये सुरवन्दिते जय कामप्रदे तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्या चतुर्दश्याम् उपवासी नरोत्तम संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृण्वाद्भक्त्या तव देवी समुद्भवम्। श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भोजनी भायतानने सुरारीरक्ष्य स्तुतिपातनोत्सुके त्रयीमयी देवनुते नमामि। शितशिते रक्तपिशङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परे शान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्था नियन्त्यते ज्योतिरूपणे प्रणतोऽस्मि परावीरां कामेश्वरी नमोऽस्तु ते। दृष्टा करालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपालहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डी कुलमालास्ये तीक्ष्णदृष्टमहाबले शौयानस्थिते देवी कामेश्वरी नमोऽस्तु ते। जय कामेश चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जय जय जम्भे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी हरिप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूपप्रदीपे च नीलकूटनिवासिनी निशुम्भशुम्भमथनी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। वपानाढ्यवक्त्रे। त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। छागतुष्टे महाभीमे कामाख्ये सुरवन्दिते जयकामप्रदे तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्या चतुर्दश्याम् उपवासी नरोत्तमः संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृण्वाद्भक्त्या तव देवी समुद्भवम्। श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भोजनिभायतानने सुरारिरक्ष्यस्तुतिपातनोत्सुके त्रयीमयी देवनुते नमामि। शितशिते रक्तपिशङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परे शान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्था नियन्त्यते ज्योतिरूपणे प्रणतोऽस्मि परावीरां कामेश्वरी नमोऽस्तु ते। दृष्टा करालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपालहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डी कुलमालास्ये तीक्ष्णदृष्टमहाबली शौयानस्थिते देवी कामेश्वरी नमोऽस्तु ते। जय कामेशि चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जय जय जम्भे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी हरिप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूपप्रदीपे च नीलकूटनिवासिनी निशुम्भशुम्भमथनी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। वपानाड्यवक्त्रे त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। छागतुष्टे महाभीमे कामाख्ये सुरवन्दिते जयकामप्रदे तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्या चतुर्दश्याम् उपवासी नरोत्तमः संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृण्वाद्भक्त्या तव देवी समुद्भवम्। श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भोजनिभायतानने सुरारिरक्ष्यस्तुतिपातनोत्सुके त्रयीमयी देवनुते नमामि। शितशिते रक्तपिशङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परेशान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्था नियन्त्यते ज्योतिरूपणे प्रणतोऽस्मि परावीरां कामेश्वरी नमोऽस्तु ते। दृष्टा करालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपालहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डी कुलमालास्ये तीक्ष्णदृष्टमहाबले शौयानस्थिते देवी कामेश्वरी नमोऽस्तु ते। जय कामेश चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जय जय जम्भे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी हरिप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूपप्रदीपे च नीलकूटनिवासिनी निशुम्भशुम्भमथनी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। वपानाढ्यवक्त्रे त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। छागतुष्टे महाभीमे कामख्ये सुरवन्दिते जयकामप्रदे तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्या चतुर्दश्याम् उपवासी नरोत्तम संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृण्वाद्भक्त्या तव देवी समुद्भवम्। श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भुजनिभायतानने सुरारीरक्ष स्तुतिपातनोत्सुके त्रयीमयी देवनुते नमामि। शितशिते रक्तपिशङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परेशान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्था नियन्त्यते ज्योतिरूपणे प्रणतोऽस्मि परावीरां कामेश्वरी नमोऽस्तु ते। दृष्टा करालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपालहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डी कुलमालास्ये तीक्ष्णदृष्टमहाबले शौयानस्थिते देवी कामेश्वरी नमोऽस्तु ते। जय कामेश चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जय जय जम्भे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। काली करालविक्रान्ते कामेश्वरी नमोऽस्तु ते। काली करालविक्रान्ते कामेश्वरी हरिप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूपप्रदीपे च नीलकूटनिवासिनी निशुम्भशुम्भमथनी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। वपानाढ्यवक्त्रे त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। छागतुष्टे महाभीमे कामाख्ये सुरवन्दिते जयकां तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्या चतुर्दश्याम् उपवासी नरोत्तम संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृण्वाद्भक्त्या तव देवी समुद्भवम्। श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भुजनिभायतानने सुरारिरक्ष्यस्तुतिपातनोत्सुके त्रयीमयी देवनुते नमामि। शितशिते रक्तपिशङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामायि कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परे शान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्था नियन्त्यते ज्योतिरूपणे प्रणतोऽस्मि परावीरां कामेश्वरी नमोऽस्तु ते। दृष्टा करालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपालहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डी कुलमालास्ये तीक्ष्णदृष्टमहाबले शौयानस्थिते देवी कामेश्वरी नमोऽस्तु ते। जय कामेश चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जय जय जम्भे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। काली करालविक्रान्ते कामेश्वरी नमोऽस्तु ते। काली करालविक्रान्ते कामेश्वरी हरिप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूपप्रदीपे च नीलकूटनिवासिनी निशुम्भशुम्भमथनी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। वपानाढ्यवक्त्रे त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। छागतुष्टे महाभीमे कामाख्ये सुरवन्दिते जयकां प्रदे तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्या चतुर्दश्याम् उपवासी नरोत्तम संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृण्वाद्भक्त्या तव देवी समुद्भवम्। श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भोजनिभायतानने सुरारिरक्ष्यस्तुतिपातनोत्सुके त्रयीमयी देवनुते नमामि। शितशिते रक्तपिशङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परे शान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्था नियन्त्यते ज्योतिरूपणे प्रणतोऽस्मि परावीरां कामेश्वरी नमोऽस्तु ते। दृष्टा करालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपालहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डी कुलमालास्ये तीक्ष्णदृष्टमहाबले शौयानस्थिते देवी कामेश्वरी नमोऽस्तु ते। जय कामेश चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जय जय जम्भे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी हरिप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूपप्रदीपे च नीलकूटनिवासिनी निशुम्भशुम्भमथनी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। वपानाड्यवक्त्रे त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। छागतुष्टे महाभीमे कामाख्ये सुरवन्दिते जयकां प्रदे तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्या चतुर्दश्याम् उपवासी नरोत्तमः संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृण्वाद्भक्त्या तव देवी समुद्भवम्। श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भोजनिभायतानने सुरारिरक्ष्यस्तुतिपातनोत्सुके त्रयीमयी देवनुते नमामि। शितशिते रक्तपिशङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परे शान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्था नियन्त्यते ज्योतिरूपणे प्रणतोऽस्मि परावीरां कामेश्वरी नमोऽस्तु ते। दृष्टा करालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपालहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डी कुलमालास्ये तीक्ष्णदृष्टमहाबली श्रौयानस्थिते देवी कामेश्वरी नमोऽस्तु ते। जय कामेश चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कामेश्वरी नमोऽस्तु ते। विश्वमूर्ते शुभे शुद्धे विरूपाक्षी त्रिलोचने भीमरूपे शिवे विद्ये कामेश्वरी नमोऽस्तु ते। माला जय जय जम्भे भूताक्षी क्षुभिते क्षये महामाये महेशानी कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी नमोऽस्तु ते। काली कराल विक्रान्ते कामेश्वरी हरिप्रिये सर्वशास्त्रसारभूते कामेश्वरी नमोऽस्तु ते। कामरूपप्रदीपे च नीलकूटनिवासिनी निशुम्भशुम्भमथनी कामेश्वरी नमोऽस्तु ते। कामाख्ये कामरूपस्थे कामेश्वरी हरिप्रिये कामनां देहि मे नित्यं कामेश्वरी नमोऽस्तु ते। वपानाड्यवक्त्रे त्रिभुवनेश्वरी महिषासुरवधे देवी कामेश्वरी नमोऽस्तु ते। छागतुष्टे महाभीमे कामाख्ये सुरवन्दिते जय कामप्रदे तुष्टे कामेश्वरी नमोऽस्तु ते। भ्रष्टराज्यो यदा राजा नवम्यां नियतः शुचिः अष्टम्या चतुर्दश्याम् उपवासी नरोत्तम संवत्सरेण लभते राज्यं निष्कण्टकं पुनः। य इदं शृण्वाद्भक्त्या तव देवी समुद्भवम्। श्रीकामरूपेश्वरी भास्करप्रभे प्रकाशिताम्भोजनिभायतानने सुरारिरक्ष्य स्तुतिपातनोत्सुके त्रयीमयी देवनुते नमामि। शितशिते रक्तपिशङ्गविग्रहे रूपाणि यस्याः प्रतिभान्ति तानि विकाररूपा च विकल्पितानि शुभाशुभानामपि तां नमामि। कामरूपसमुद्भूते कामपीठावतंसके विश्वाधारे महामाये कामेश्वरी नमोऽस्तु ते। अव्यक्तविग्रहे शान्ते सन्तते कामरूपिणी कालगम्ये परे शान्ते कामेश्वरी नमोऽस्तु ते। या सुषुम्नान्तरालस्था नियन्त्यते ज्योतिरूपणे प्रणतोऽस्मि परावीरां कामेश्वरी नमोऽस्तु ते। दृष्टा करालवदने मुण्डमालोपशोभिते सर्वतः सर्वगे देवी कामेश्वरी नमोऽस्तु ते। चामुण्डे च महाकाली काली कपालहारिणी पाशहस्ते दण्डहस्ते कामेश्वरी नमोऽस्तु ते। चामुण्डी कुलमालास्ये तीक्ष्णदृष्टमहाबली श्रौयानस्थिते देवी कामेश्वरी नमोऽस्तु ते।